हरि ॐ श्री गुरुभ्यो नमः। हरिः ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ध्यानं पीताम्बरं करविराजितशङ्खचक्रकौमोदगी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चतुर्थं दशकम्। अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यतां मम कुरुष्व तावतीं कल्यते भवतुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम्। ब्रह्मचर्यदृढतातिभिर्न्यमेराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्दतं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादधापहृत्यास्महे भवतुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेमधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिदाङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजसुषुन्मया शनैः लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवळर्क्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते
आस्थितोऽधमहरालये यदा शेषवक्त्रदहनोष्मणार्द्यते ईयते भवतु पाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽधवा वसन् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृत्तिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मकभवद्गुणोदयानुच्चरन्दमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तदामृतं च समभूनान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना कालः कर्मगुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवञ्च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता भवता संज्योतिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं त्वत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमातिविधतामासाद्य वैकारिकः भूयस्तैजसतामसा विधि भवन्नाद्येन सत्त्वात्मना
देवानिन्द्रियमानिनो कृददिशा वातार्कपाश्यश्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधिः श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्दः करणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योमततः ससर्जिथ विभो स्पर्शन्ततो मारुतम् तस्माद्रूपमतो महोधचरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितम् भूदग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणो देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगुणस्त्वत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृधाश्चतुर्दश जगद्रूपं विराडाह्वयम् साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट्पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ षष्ठं दशकं विराट् देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयतागतस्य पातालमीश तव पादतलं वदन्ति पादोर्ध्वदेशमभिदेवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमधो सुतलं च जानु किञ्चोरुभागयुगलन् वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु भालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यर्थ एवं जगन्मयतनो जगदाश्रितैरप्यन्यर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवघनास्तव केशपाशाः उल्लासि चिल्लियुगलन्द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलन्तव नासिके द्वे
लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च दशनाशमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलं वचनमीशशकुन्तपङ्क्तिः सिद्धादयः स्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगन्तव धर्मदेवः पृष्ठ्वन्दधर्म इह देवमनः सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनन्तु सन्ध्ये शेभः प्रजाप्रतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहुचारूरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधरः क्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोमजीयादिदं वपुरनिर्वचनीयमीश ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तमं दशकम् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकारविकसन्नानासि सृक्ष्यारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत्पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमन्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमाततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विगुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो
यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावतातद्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्तसर्वशमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन्तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदी प्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं विश्वेशान्तवरूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन्दिशाम् आवृण्वानमुदारमन्दहसि दस्यन्दः प्रसन्नाननम् राजत्कम्बुगदारिपङ्गजदरः श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाधोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्ट त्वन्तां भजे आताम्रे चरणे विनम्रमधतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाखताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ओम श्री गुरु